शिक्षयः किं भवति इति प्रश्नमात्र भवति एव। अङ्गः वर्तते, अङ्गः न वर्तते, सम्बन्धः नास्ति, किमपि न। अत्यन्त सरलः प्रश्नः एव। लघुबालानां कृते अपि यदि पृच्छामः चेत् ते अपि अस्य उत्तरं वक्तुम् अर्हन्ति एव। शिक्षणं शिक्षया किं भवति यदि पश्यामः चेत् एतस्य समीचीनम् उत्तरं भवति शिक्षणं शिक्षयः किं भवति, अङ्गः भवति। शिक्षणं शिक्षया किं भवति, एकम् अङ्गः भवति, पाठ भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। छात्र केन्द्रित शिक्षणस्य आशयः कः? छात्र केन्द्रित शिक्षणस्य आशयः कः? प्रत्येक छात्रस्य निःशुल्क शिक्षा, शिक्षणे छात्राणां पूर्ण सहयोगः, अत्रेभ्यः स्वातन्त्र्य प्रदानं, प्रत्येकं छात्रस्य आवश्यकता ध्यानं न। किञ्चित् एकवारं विकल्पान् अवगच्छन्तु एव। छात्र केन्द्रित शिक्षया आशयः कः इत्युक्ते छात्र केन्द्रित इत्युक्ते छात्राणाम् आधारित शिक्षा। छात्राः यथा इच्छन्ति तेषाम् अनुगुणमेव शिक्षा भवति एव। विकल्पान् एकवारम् अवगच्छन्तु। प्रत्येक छात्रस्य निःशुल्क शिक्षा। यदि प्रत्येक छात्रस्य कृते वयं निःशुल्क शिक्षायाः व्यवस्थां कुर्मः चेत् समीचीनम् अस्ति, किन्तु अनेन साकं शिक्षा छात्रकेन्द्रित भविष्यति वा, अत्र संशयः भवति। अत्रापि एकं विषयं ज्ञातव्यम् अस्ति। निःशुल्क प्रत्येक छात्रस्य कृते निःशुल्क शिक्षा इति कुत्र उल्लिखितं भवति? अस्माकं संविधाने एव उल्लिखितं भवति। 45 अनुच्छेदे एव तत्र उल्लिखितः अस्ति 6 वर्ष आयुतः आरभ्य 15 पर्यन्तं प्रत्येक छात्रस्य कृते छात्रायाः कृते अपि शिक्षणं निःशुल्क भवेत्, तस्य व्यवस्था केन्द्र पुनश्च राज्य सर्वकारस्य एव दायित्वम् अस्ति इति। प्रत्येक छात्रस्य निःशुल्क शिक्षा छात्रकेन्द्रित शिक्षा न भवति एव। तथैव शिक्षण छात्राणां पूर्ण सहयोगः इत्युक्ते शिक्षाक्षेत्रे छात्राणाम् आवश्यकतानुगुणं व्यवस्था करणीया भविष्यति, पुनः छात्राः अपि आवश्यकतानुगुणमपि सहयोगं करिष्यन्ति। अत्रैव स्वातन्त्र्यप्रदानं छात्रकेन्द्रितः अस्ति, अतः छात्राणां स्वतन्त्रता दद्मः वा, अन्ये छात्राः विशृङ्खलिताः भविष्यन्ति, अतः अयं विकल्पः न भवति एव। प्रत्येकं छात्रस्य आवश्यकता ह्य ध्यानं न। छात्राणाम् आवश्यकता यदि ध्यानं न दद्मः चेत् किं वा ते उत्तमाः भविष्यन्ति वा न। अतः समीचीनविकल्पः यदि पश्यामः चेत् अत्र समीचीनविकल्पः भवति शिक्षणे छात्राणां पूर्ण सहयोगः। शिक्षाक्षेत्रे छात्राणां पूर्ण सहयोगः एव छात्रकेन्द्रित शिक्षा इति उच्यते एव। परवर्ती प्रश्नं प्रति गच्छामः। माध्यमिकस्तरे संस्कृतशिक्षायाः उद्देश्यं भवितुम् अर्हति। विद्यालयस्तरविषये अत्र पृच्छति। प्रारम्भिकसमये स्तरानपि अवगच्छन्तु। प्राथमिकस्तर भवति कक्षा प्रथमीतः कक्षा पञ्चमी पर्यन्तं, माध्यमिक भवति षष्ठीतः अष्टमी पर्यन्तं, तदनु उच्च माध्यमिक भवति परवर्ती समये एव आगमिष्यति नवमीतः द्वादशी कक्षा पर्यन्तमेव भवति उच्च माध्यमिक इति। अतः प्रश्नमत्र करोति माध्यमिकस्तरे संस्कृतशिक्षायाः उद्देश्यं भवितुम् अर्हति। प्रायतः भवन्तः द्रष्टुम् अर्हन्ति प्राथमिकस्तरे संस्कृतशिक्षा एव न भवति। प्रायः क्वचित् स्थाने प्राथमिकस्तरे भवति संस्कृतम्, अन्यथा प्राथमिकस्तरे समग्र भारते अपि पश्यन्ति चेत् कुत्रापि संस्कृतस्य तथा व्यवस्था नास्ति एव। उच्चमाध्यमिकस्तरे वैकल्पिकः भवति, अतः एतस्यापि उद्देश्यं वक्तुं न पारयामः। माध्यमिकस्तरे सर्वत्र सम्पूर्ण भारतवर्षे अनिवार्यरूपेण एव भवति एव। अतः माध्यमिकस्तरे संस्कृतशिक्षा उद्देश्यं किं भवितुम् अर्हति? शास्त्रज्ञानं, प्रतिस्पर्धा भाववृद्धि, उत्साहवर्धनं, संस्कृते परिचयः। समीचीनम् उत्तरं किं भवितुम् अर्हति भवन्तः वक्तुम् अर्हन्ति एव। यदि पश्यामः चेत् माध्यमिकस्तरे संस्कृतशिक्षा उद्देश्यं किं भवितुम् अर्हति? संस्कृतेः परिचयः। प्रारम्भिकसमये संस्कृतेः परिचयः एव तेषां कृते दातव्यं, तदुपरान्ते एव उत्साहवर्धनं करणीयमेव। ते यथा अग्रिमसमये ते पठिष्यन्ति इत्युक्ते उच्चमाध्यमिकस्तरे तदर्थम् उत्साहप्रदानं करणीयमेव। किन्तु माध्यमिकस्तरे संस्कृतशिक्षा उद्देश्यं किं भवितुम् अर्हति? संस्कृते परिचय। तेषां संस्कृते सामान्य परिचय भवतु, शब्दरूपान्ते अवगच्छन्तु, केचन नूतन शब्दान् अपि जानन्तु। एतत् सर्वमेव तेषां माध्यमिकस्तरे संस्कृतशिक्षायाः उद्देश्यं भवितुम् अर्हति एव। शास्त्रज्ञानं कुत्र भवति इत्युक्ते ते यदा शास्त्राणि पठितुम् आरभन्ति इत्युक्ते उच्चमाध्यमिकस्तरे प्रतिस्पर्धाभाववृद्धि एतदपि भवति उच्चविद्यालयेषु, उत्साहवर्धनमपि तत्रैव आगच्छति। तत् सम्यक् विकल्पः अत्र संस्कृते परिचयः इति। परवर्ती प्रश्नं प्रति गच्छामः। एतेषु कः गुरुः उत्तमः भवति? ये खलु अधोभागे 4 विकल्पाः सन्ति, तेषु कः गुरुः उत्तमः भवितुम् अर्हति? आत्मसंयमी, विद्वान्, चरित्रवान्, उपयुक्तत्रयम्। किञ्चित् मित्राणि एतद् विकल्पम् अवगच्छन्तु। यदि कुत्रचित् उपयुक्तत्रयम् इति विकल्पः भवति, यदि कुत्रचित् किम् आगच्छति विकल्पः उपयुक्तत्रयम् इति,
तत्र निस्सन्देहेन निस्संकया भवन्तः उपयुक्तत्रयमिति उपयुक्तसर्वान् इति चेतुम् अर्हन्ति एव। यतोहि तादृशा विकल्पा एव सर्वदा योग्या भवन्ति एव। तथैव एकः उत्तमगुरुः कः भवितुम् अर्हति? यः आत्मसंयमी भवेत्। तादृशः शिक्षकाणाम् आवश्यकता अस्ति। यः शिक्षकः आत्मसंयमी भवेत्, अथवा यदि किमपि छात्रं दृष्ट्वा अथवा किमपि विद्यालयस्य द्रव्यं दृष्ट्वा यदि सः लोभान्वितः भवति चेत् तत्र तु बहु समस्या भवति एव। अतः सर्वदा शिक्षकः आत्मसंयमी भवेत्, तदुपरान्त् विद्वान् भवेत्। यदि आत्मसंयमी भवति किन्तु विद्वान् नास्ति चेदपि समस्या अस्ति। अतः विद्वान् अपि एकः शिक्षकः अथवा एकः गुरुः भवेत् एव। पुनश्च चरित्रवान्, उत्तम चरित्रवान् अपि भवेत् एव। अन्यथा यदि स्खलन प्रकृति सम्बद्धीय भवति, यदि उत्तम चरित्रं न भवति, चोरी प्रकृति भवति, नारीं दृष्ट्वा यदि हीनभावनया पश्यति, तेनापि समस्या अस्ति। अतः उत्तम चरित्रयुक्त अपि भवेत् एव। अतः समीचीन विकल्पः अत्र किं भवितुम् अर्हति? उपयुक्तत्रयम् इति। एकस्य एतेषु कः गुरुत्वं भवितुम् अर्हति? न उपयुक्तत्रयम्। एकः शिक्षकः आत्मसंयमी भवेत्, विद्वान् भवेत्, चरित्रवान् भवेत्, समयानुवर्तिता भवेत्, अनेनैव एकः उत्तमशिक्षकः भवितुम् अर्हति एव। अतः सम्यक् विकल्पः अत्र भवितुम् अर्हति एव। आत्मसंयमी, विद्वान्, चरित्रवान्, अतः उपयुक्तत्रयम् इति। परवर्ती प्रश्नं प्रति गच्छामः एव। परवर्ती प्रश्नः अस्ति बालकस्य प्रथमगुरुः कः? प्रश्नः भवति बालकस्य प्रथमगुरुः कः इति। माता, पिता, परिवारः, प्राथमिकशिक्षकः। अत्यन्त सरलः एव प्रश्नः अस्ति। बालकस्य प्रथमगुरुः कः भवितुम् अर्हति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव। बालकस्य प्रथमगुरुः अस्ति माता। बालकस्य प्रथमगुरुः कः भवति? माता। यथा अभिमन्यु इति उदाहरणं रूपेण भवन्तः ग्रहीतुम् अर्हन्ति। यदा अभिमन्यु मातुः गर्भे एव आसीत् तस्मिन् समये एव सः किं कृतवान् नाम विद्याम् अधीतवान्। तथैव ध्रुवः अपि मातृगर्भे यदा आसीत् तस्मिन् समये सः अपि किं बहूनि ज्ञानानि अधीतवान् एव। तथैव अष्टवक्रः अपि यदा मातुः गर्भे आसीत् तस्मिन् समये अपि सः बहु शास्त्रम् अधीतवान् एव। अतः कथनस्य अत्र अभिप्रायं भवति बालकस्य प्रथमगुरुः कः भवितुम् अर्हति? बालकस्य प्रथमगुरुः माता एव भवति एव। तदुपरान्त् पिता भवति, पुनश्च परिवारस्य नाम आगच्छति। परिवार इत्युक्ते तत्र भ्राता, भगिनी, पुनश्च इतोपि पितामहः, मातामहः, एते सर्वे भवन्ति। अनन्तरं विद्यालयस्य क्षेत्रेषु प्राथमिकशिक्षकः भवति एव। विद्यालये नाम प्रथमगुरुः कः भवति इत्युक्ते तत्र प्राथमिकशिक्षकः इति भवन्तः चेतुम् अर्हन्ति। किन्तु बालकस्य प्रथमगुरुः कः भवितुम् अर्हति इत्युक्ते तत्र माता इति सर्वदा एव वक्तव्यमेव। बालकस्य प्रथमगुरुः माता एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। पश्यामः अध्यापकः आत्मनः निन्दकेन छात्रेण सह कथं व्यवहरेत्? एकः अध्यापकः आत्मनः निन्दकेन छात्रेण सह कथं व्यवहरेत्? एकः छात्रेण सह कथं व्यवहारं करणीयं? शत्रुवत्, मित्रवत्, अवहेलनापूर्वकं, निन्दकवत्। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अध्यापकः आत्मनं निन्दकेन छात्रेण सह कथं व्यवहरेत्? शत्रुवत्, मित्रवत्, अवहेलनापूर्वकं, निन्दकवत्। चिन्तयन्तु, भवान् एकः शिक्षकः अस्ति। भवान् छात्रैः साकं कथं व्यवहारं करिष्यति? छात्रस्य शत्रुवत् सर्वदा समस्या मध्ये पातयिष्यति वा? न। मित्रवत् व्यवहारं करिष्यति वा? यथा मित्राः आचरन्ति उपयुक्तसमये सहायता प्रदानं, यदि कमपि विषयं न अवगच्छति चेत् तं विषयं तं बोधयामः, मित्रवत् व्यवहारं करिष्यति वा? अथवा अवहेलनपूर्वकम् अवहेलनं करिष्यति, न छात्रं न पश्यति, तस्य मुखं न पश्यति, एतादृशं करिष्यति। अतः एतदपि न भवितुम् अर्हति। परवर्ती विकल्पः अस्ति निन्दकवत्, निन्दां सर्वदा तं करिष्यति वा? न। अतः समीचीनः विकल्पः किं भवति अत्र? मित्रवत् इति। अध्यापकः आत्मनं निन्दकेन छात्रेण सह कथं व्यवहरेत्? मित्रवत् एव व्यवहारं करणीयमेव। परवर्ती प्रश्नं प्रति गच्छामः। मारिया माण्टेसरी महोदयः योगदानम् अस्ति पूर्वप्राथमिकशिक्षायां, पुनश्च प्रौढशिक्षायां, माध्यमिकशिक्षायां, उच्चशिक्षायां। चत्वारः विकल्पाः सन्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। माण्टेसरी महोदयः योगदानम् अस्ति कस्मिन् शिक्षया साकं? पश्यामः चेत् समीचीनम् उत्तरं भवति पूर्वप्राथमिकशिक्षायां। मारिया माण्टेसरी महोदयस्य योगदानं कुत्र भवति? पूर्वप्राथमिकशिक्षायां। प्राथमिकशिक्षायां लेखनकौशले एव एतस्य योगदानम् अधिकं भवति। माण्टेसरी महोदय लेखनकौशलविषये वदति। लेखनसमये छात्रस्य अङ्गत्रयं कार्यं करोति। तत्र भवति चक्षुः, हस्तः, पुनश्च मस्तिष्कः।
एतेषां सर्वेषाम् अङ्गानां कार्यं तस्मिन् समये चलति एव। मारिया मोन्टेसरी महोदयस्य योगदानं भवति पूर्वप्राथमिकशिक्षया साकमेव। परवर्ती प्रश्नं प्रति गच्छामः। उत्तम अध्यापकस्य लक्षणं भवति यत् एकस्य उत्तम अध्यापकस्य लक्षणं कीदृशं भवेत् इति प्रश्नं करोति एव। सर्वदा स्मितवदनः, सर्वदा हसहसमुखः भविष्यति, छात्राणां नाम्ना एव सम्बोधकः, अयमपि कश्चन गुण उत्तमः भवेत् एव। प्रत्येकछात्रं प्रति अवधानं, प्रत्येकं छात्रमपि पृच्छति हा भवान् किं कृतवान् किं न कृतवान्, प्रत्येकछात्रं ध्यानं ददाति, अयं विकल्पः सम्यक् भवति। प्राक् उक्तं त्रयमपि अथवा उपरक्तत्रयमपि सम्यक् एव। पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव। उत्तम अध्यापकस्य लक्षणं भवति यत् प्राग् उक्तं त्रयम्। एकः अध्यापकः सर्वदा स्मितवदनः भवेत्। सर्वदा कक्षां प्रति एकः शिक्षकः यदा गच्छति हसमुखः भूत्वा एव गन्तव्यं, सः हसन् एव गन्तव्यम्। अन्यथा यदि दुःखितः भूत्वा गच्छति चेत् कक्षा सम्पूर्ण निरसा भवति। सर्वदा हसित्वा एव गन्तव्यम्। येन शिक्षकाः किं भवन्ति, येन छात्राः अपि अत्यन्त आनन्दिताः भवन्ति। वयम् अद्य एकं नूतनं विषयं पठामः इति शिक्षकः विरक्तः भूत्वा यदि कक्षां प्रति गच्छति चेत् छात्राः अपि विरक्ताः भवन्ति। प्रत्येकं छात्रं नाम्ना सम्बोधनं करणीयं। यदा कदापि अस्माकं कक्षां प्रति गन्तव्यं तस्मिन् समये किं करणीयं, प्रत्येकछात्रं नाम्ना एव सम्बोधनं करणीयं। रमेश महोदयः भवान् वदतु, काजल भगिनी भवती वदतु, एवं प्रकारेण सर्व। अन्यथा केचन शिक्षकाः भवन्ति किं कुर्वन्ति, भवान् वदतु इति न वदन्ति, तस्य अङ्गं दृष्ट्वा सः किञ्चित् वामनः अस्ति, अरे बाङ्गरा भवान् वदतु, भवान् कृष्णकाय भवान् वदतु, एवं प्रकारेण नाम्ना एव न वक्तव्यं, नाम्ना एव सम्बोधनं करणीयं। प्रत्येकछात्रं प्रति अपि अवधानं दातव्यम्। अतः सम्यक् विकल्पः अत्र प्रागुक्तं त्रयमिति। परवर्ती प्रश्नः अस्ति, छात्राणाम् अशुद्ध संस्कृत उच्चारणस्य परिष्करणार्थम् एषा प्रक्रिया अनुष्ठीयते। छात्राः पठनसमये अशुद्धं कुर्वन्ति, अतः तेषाम् अशुद्धतायाः निवारणार्थं का प्रक्रिया भवति एव। संस्कृतगीतालापः, उच्चारण पुनरुच्चारण विधि, समान अक्षरयुक्तानां श्लोकानां वाचनम् अथवा उपयुक्तत्रयम्। पूर्वमेव अहम् उक्तवान्, यत्र उपयुक्तत्रयम् इति विकल्पः भवति तद् विकल्पः सर्वदा चेतव्यम्। एतत् सर्वदा स्मरणे स्थापनीयम्। इदानीं पर्यन्तं वयं यत्र कुत्रापि दृष्टवन्तः सर्वत्र तथैव अस्ति। उपयुक्तत्रयम् इति यत्र कुत्रापि लिखितं भवति सः विकल्पः सर्वदा सम्यक् भवति एव। तथैव पश्यन्तु, छात्राणाम् अशुद्ध संस्कृत उच्चारणस्य परिष्करणार्थं का प्रक्रिया अनुष्ठीयते। संस्कृतगीतालापस्य, गीतायाः यदि प्रतियोगिता कुर्मः तेन अपि छात्राणां गीतस्य अभ्यासः भवितुम् अर्हति एव। उच्चारण पुनरुच्चारण विधि, एकं शब्दं शिक्षकः वदति, उच्चारणं करोति, छात्रान् पुनश्च उच्चारणं कर्तुं वदति, एषा प्रक्रिया भवति उच्चारण पुनरुच्चारण विधि इति। एषा प्रक्रिया अपि कर्तुम् अर्हति। समान अक्षरयुक्तानां श्लोकानां वाचनं, यथा समानरूपेण यदि कश्चन श्लोकः अस्ति तादृशान् श्लोकान् अपि वाचनार्थमपि बोधयामः चेत् तेन अपि छात्राणां बहु लाभः भवति एव। अतः उपयुक्तत्रयमपि विकल्पः सम्यक् भवति, शुद्धं भवति। अतः अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति, उपयुक्तत्रयम् अपि इति विकल्पः सम्यक् भवितुम् अत्र अर्हति एव। छात्राणाम् अशुद्ध संस्कृत उच्चारणस्य परिष्करणार्थं का प्रक्रिया अनुष्ठीयते। संस्कृतगीतालापः कर्तुं शक्नुमः, संस्कृत उच्चारण पुनरुच्चारण विधिं पालयितुं शक्नुमः, समान अक्षरयुक्तानां श्लोकानाम् अपि वाचनं कर्तुम् अपि शक्नुमः एव। समीचीनविकल्पः अत्र उपयुक्तत्रयम् इति भवति एव। परवर्ती प्रश्नः अस्ति, यदि कश्चित् छात्रः अध्यापकस्य वचनं न अनुपालयति तर्हि किं करणीयम्। कक्षासु वयं पश्यामः तादृशाः बहवः छात्राः भवन्ति एव, ये खलु सदृशाः भवन्ति। तादृशाः छात्राः किं कुर्वन्ति, कदाचित् कक्षायां शिक्षकस्य वचनम्, अध्यापकस्य वचनं न अनुपालयन्ति। तस्मिन् स्थाने भवान् किं करिष्यति, तस्मिन् अवधानं न देयं, सः दुष्टः भवति, इदानीं भवान् तमेव न पश्यति, एवं करिष्यति वा। व्यक्तिगतरूपेण सः बोधनीय, व्यक्तिगतरूपेण आहूय तं बोधयिष्यति, हाँ भवान् एतत् करोतु अथवा न करोतु, एवं वदिष्यति। शारीरिकरूपेण सः दण्डनीयः, एषः दुष्टः भवति अथवा अत्यधिकदुष्टं भवति, अतः तस्मिन् वयं दण्डं दद्मः, एतत् कदापि न करणीयमेव। अवधानं न दद्मः चेत् सः अधिकदुष्टः भविष्यति, अतः एतदपि न भविष्यति। अभिभावकान् आहूय विचारः करणीयः। अन्तिमसमये भवान् अभिभावकान् आहूय किं विचारं करिष्यति वा, अयं विकल्पः भवितुम् अर्हति। किन्तु सर्वोत्तमविकल्पः किम् अस्ति, यदि कश्चन छात्रः कक्षायां यदि अत्यधिकदुष्टः भवति तर्हि व्यक्तिगतरूपेण आहूय तस्मै बोधनीयमेव, एवं करोतु अथवा एवं न करोतु, एवं प्रकारेण बोधनीयः एव। इदानीं पश्यन्तु,
अन्य विकल्पः किमर्थम् अशुद्धः भवन्ति? वयं तु पश्यामः, यदि कश्चन छात्रः कक्षायां दुष्टः भवति चेत् शिक्षकदण्डं ददाति अथवा तस्मिन् किम् अवधानं न ददाति, तथापि किमर्थम् अशुद्धं भवति? प्रारम्भिकसमये छात्रान् वक्तव्यं, व्यक्तिगतरूपेण बोधनीयः। तथापि यदि सः न शृणोति चेत् द्वितीयपक्षे यः तस्य विद्यालयस्य प्रधानशिक्षकः अस्ति तस्मै वक्तव्यं। तथापि यदि न अनुपालयति तर्हि अभिभावकानां कृते वक्तव्यम्। अनन्तरं दण्डं दातव्यं। तदुपरान्त तथापि दण्डप्रदानात् परमपि यदि न शृणोति चेत् तस्मिन् अवधानं न दातव्यं। कदाचित् अभिभावकपर्यन्तं गच्छति, तदुपरान्त अग्रे न गच्छति एव। अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं किं भवति? व्यक्तिगतरूपेण बोधनीयः इति। परवर्ती प्रश्नः अस्ति, शिक्षणस्य प्रधान उद्देश्यम् इदमेव। एतेषु किं शिक्षणस्य प्रधान उद्देश्यं भवति? पाण्डित्यप्रदर्शनं, वेतनप्राप्ति, बालाधिगमः, पाठ्यक्रमपूरणम्। पश्यामः चेत् समीचीनम् उत्तरम् अत्र किं भवति? शिक्षणस्य प्रधान उद्देश्यं किं भवति? बालाधिगमः। बालानां विषय अधिगमः भवतु, बालाः विषयम् अवगच्छन्तु, तदेव अस्माकं सर्वदा मुख्यलक्ष्यमेव भवेत् एव। शिक्षणस्य प्रधान उद्देश्यं किम् अस्ति? किशोरस्य पाण्डित्यं प्रदर्शयति चेत् शिक्षणं नाम सुलभः न भवति। वेतनं प्राप्नोमि अतः पाठयामि, अनेनापि छात्राणां लाभः न भवति। बालानाम् अधिगमः यथा भविष्यत् तदर्थं सर्वदा प्रयासः करणीयः एव। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षा इत्युक्ते एकं पुस्तकं, विद्यालयः, ज्ञानः, अनुभवश्च व्यवसायः। शिक्षा इत्युक्ते किं भवति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति, शिक्षा इत्युक्ते ज्ञानम्, अनुभवश्च। वयं यत् पठामः पुनश्च यद् अनुभवं कुर्मः, एतद्द्वयमेव शिक्षा इति उच्यते एव। शिक्षा इत्युक्ते किं भवति? ज्ञानं पुनश्च अनुभवः। शिक्षा एकस्मिन् पुस्तके कदापि निहितं न भवति, विद्यालयतः अपि शिक्षाप्राप्तिः न भवति, व्यवसायद्वारा अपि शिक्षाप्राप्तिः न भवति। शिक्षा इत्युक्ते किं भवति? ज्ञानं पुनश्च अनुभवः। वयम् अनुभवात् एव ज्ञानं ग्रहणं कर्तुं शक्नुमः, पठित्वा ज्ञानं ग्रहीतुं शक्नुमः। अतः शिक्षा इत्युक्ते ज्ञानम्, अनुभवं च इति सिद्धं भवति। परवर्ती प्रश्नः अस्ति, शिक्षायाः केन्द्रबिन्दुः अयमेव भवेत्। प्रधानाचार्यः, शिक्षकः, शिक्षार्थी, शिक्षकगणः। पश्यामः चेत् अत्र समीचीन उत्तरं भवति, शिक्षायाः केन्द्रबिन्दुः भवेत् शिक्षार्थी अथवा विद्यार्थी। विद्यार्थी अथवा शिक्षार्थी शिक्षायाः केन्द्रबिन्दुः भवेत् एव। प्रधानाचार्यः न, शिक्षकः न, शिक्षकगणः अपि न। समीचीन विकल्पः भवति अत्र शिक्षार्थी इति। शिक्षायाः केन्द्रबिन्दुः कः भवेत्? शिक्षार्थी एव भवेत्, विद्यार्थी एव भवेत्। विद्यार्थिं विना शिक्षा न भवति एव। परवर्ती प्रश्नः अस्ति, यूनेस्को संस्थायाः उद्देश्यम् अस्ति। शिक्षायाः यूनेस्को संस्थायाः उद्देश्यं किम् अस्ति? विश्वशान्तिः स्थापनम् अथवा निरक्षरता दूरीकरणं, पारस्परिक सम्बन्धवर्धनं, पूर्वोक्तत्रयमपि। पश्यामः चेत् पूर्वमपि अहम् उक्तवान्, यदि एव एतादृशविकल्पः आगच्छति चेत् सर्वदा नाम उपयुक्तत्रयमेव शुद्धं भवति। अतः अत्र समीचीनम् उत्तरं भवति पूर्वोक्तत्रयमपि। अत्र समीचीनम् उत्तरं किम् अस्ति? पूर्वोक्तत्रयमपि। यूनेस्को इति संस्थया लक्ष्यं भवति विश्वे शान्तिः विराजमाना भवतु, निरक्षरतापि दूरीकरणं भवतु, पारस्परिकसम्बन्धस्यापि स्थापनं भवतु। अतः एतस्य लक्ष्यं त्रयमेव शुद्धं भवति। परवर्ती प्रश्नं प्रति गच्छामः। भारतीय शिक्षाक्षेत्रे NAEP इत्युक्ते किम्? NAEP इति नाम संस्थायाः पूर्णनाम किम् अस्ति इति पृच्छति। नेशनल अडल्ट एजुकेशन प्रोग्राम, नवोदय एडवांस एजुकेशन प्रोग्राम अथवा नेशनल एडवांस्ड इलेक्ट्रिकल पॉलिसी, नेशनल अडल्ट एंट्रांस पॉलिसी। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति नेशनल अडल्ट एजुकेशन प्रोग्राम। भारतीय शिक्षा क्षेत्रे NAEP इत्युक्ते भवति नेशनल अडल्ट एजुकेशन प्रोग्राम। परवर्ती प्रश्नं प्रति गच्छामः। षोडश प्रश्न किम् अस्ति पश्यन्तु। वञ्चितवर्गे अन्तर्भवन्ति। वञ्चितवर्गे इत्युक्ते यद् भवति पछुआवर्ग इति वयं वदामः। SC, ST, OBC, EWS एतादृश ये वर्गाः सन्ति। वञ्चितवर्गे अन्तर्भवति केवलं शारीरिक-मानसिकदृष्ट्या वञ्चितः, सामाजिकदृष्ट्या वञ्चितः एव, आर्थिकदृष्ट्या वञ्चितः, उपयुक्तत्रयम्। पूर्वमेव उक्तवान्, यदि उपयुक्तत्रयम् आगच्छति चेत् सर्वदा उपयुक्तत्रयमेव चयनं करणीयं। ये खलु शारीरिकरूपेण अथवा मानसिकरूपेण वञ्चितः भवन्ति, इत्युक्ते कश्चन यदि पागलः अस्ति अथवा कश्चन हेण्डिकेप् यस्य हस्तः नास्ति अथवा नाम पादः नास्ति, सः शारीरिकमानसिकदृष्ट्या अपि वञ्चितः भवति। सामाजिकदृष्ट्या यथा वयं SC, ST केस्ट् मध्ये पश्यामः तदपि वञ्चितवर्गे आगच्छति।
कश्चन दरिद्र भवति चेत् स अपि किं वञ्चितवर्गे आगच्छति। अतः सम्यक् विकल्पः अत्र भवति उपयुक्तत्रयमपि इति। तथैव परवर्ती प्रश्नं प्रति गच्छामः। राष्ट्रीय महिला शिक्षा समित्याः 1958 नामान्तरं किम् अस्ति? 1958 इति समये महिला शिक्षा समित्याः नामान्तरं किम् अस्ति? कोठारी समिति, लक्ष्मीबाई देशमुख समिति, दुर्गाबाई देशमुख समिति, राममूर्ति समिति। पश्यामः चेत् कोठारी समिति कदा आगच्छति? एतस्य आगमनं भवति श्री दोला सिंह कोठारी महोदयस्य नाम्ना एव आगच्छति 1964-65 तमवर्षे एव आगच्छति। श्री दोला सिंह कोठारी महोदयस्य नाम्ना एव आगच्छति। कदा आगच्छति? 1964-65 एतस्य महोदयस्य एव नाम्ना एव आगच्छति। भारतीय शिक्षा आयोगस्य अध्यक्षः अपि आसन्। कोठारी समिति, तस्य पूर्णं नाम आसीत् श्री दोला सिंह कोठारी महोदय, तस्य नाम्ना एव आसीत् एव कोठारी समिति इति। अतः अत्र पश्यामः चेत् समीचीनं विकल्पः भवति लक्ष्मीबाई समिति, लक्ष्मीबाई देशमुख समिति एव भवति। राष्ट्रीय महिला शिक्षा समित्याः अनन्तरमेव नाम भवति। परवर्ती प्रश्नः अस्ति, सम्यक् आजीविका इतीदं पदं कस्मिन् दर्शने प्रसिद्धं? सम्यक् आजीविका इति पदं कुत्र उल्लिखितम् अस्ति? जैनदर्शनं, बौद्धदर्शनं, चार्वाकदर्शनं, न्यायदर्शनं। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति? भवन्तः वक्तुम् अर्हन्ति एव। चत्वार दर्शनानाम् एव विषये उल्लिखितः अस्ति। तेषु एकं दर्शनं किं भवति? आस्तिकम् अस्ति, न्यायदर्शनम्। अन्यत् त्रयः नास्तिकदर्शनाः सन्ति एव। नास्तिकदर्शनानि सन्ति। दर्शनानां विषये भवन्तः पठितुम् अर्हन्ति। दर्शनानां स्वतन्त्र वीडियो अपि मया निर्मितं। तत्सर्वमपि ऐ बटन् मध्ये उपलभ्यते। तस्य अपि प्लेलिस्ट् मध्ये अपि दर्शनानां सम्पर्के वीडियो उपलभ्यते एव। अत्र प्रश्नमस्ति, सम्यक् आजीविका इति इदं पदं कस्मिन् दर्शने प्रसिद्धं? जैन, बौद्ध, चार्वाक, न्याय। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव। सुखविषये एव सर्वदा उल्लिखितः भवति। कुत्र इत्युक्ते अतः सम्यक् विकल्पः अत्र भवितुम् अर्हति एव न्यायदर्शने। न्यायदर्शनमेव सम्यक् आजीविकाविषये एव वर्णितः भवति। यान्त्रिकबुद्धिः इति कस्य नामान्तरम् अस्ति? यान्त्रिकबुद्धिः, यथा यन्त्रं कार्यं करोति फटाफट कार्यं भवति, तथैव यान्त्रिकबुद्धिः इति कस्याः नामान्तरं? मूर्तबुद्धे, कुबुद्धे, सुबुद्धे, दुर्बुद्धे। पश्यामः चेत् समीचीनम् उत्तरं भवति अत्र मूर्तबुद्धे। प्रत्यक्षक्षणमध्ये एव स चिन्तयति। परवर्ती प्रश्नः अस्ति, गृहकार्यस्य उद्देश्यं भवति। विगतदिने अपि गृहकार्यस्य उद्देश्यस्य विषये अपि चर्चां कृतवन्तः एव। पुनश्च अस्ति, गृहकार्यस्य किम् उद्देश्यम् अस्ति? भाषणकौशलस्य वर्धनम्, अधीतस्य दृढीकरणं, श्रवणकौशलस्य विकासः, चयनकौशलस्य विकासः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। गृहकार्यस्य उद्देश्यं किं भवति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति गृहकार्यस्य मुख्यम् उद्देश्यं भवति अधीतविषयस्य दृढीकरणं। यत्किमपि स गृहे पठितवान् तस्य एव दृढीकरणं भवतु इत्येव तस्य गृहकार्यस्य एव मुख्यम् उद्देश्यम् एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। गृहकार्यस्य मुख्यम् उद्देश्यं किं? नाम अधीतविषयस्य दृढीकरणम् एव गृहकार्यस्य प्रमुखम् उद्देश्यं भवति एव। परवर्ती प्रश्नः अस्ति, पाठ्यक्रमनिर्माणः कः अभदय अंशः? यदा पाठ्यक्रमं वयं निर्माणं कुर्मः, पुस्तकानां रचना भवति, तस्मिन् समये एकः पुस्तकरचनाकारः केषु विषयेषु दृष्ट्वा पुस्तकस्य रचनां करोति? शिक्षकस्य स्थितिः, आनुकूल्यानि, शिक्षण उद्देश्यानि, पारिस्थितिकस्थितिः। अत्र पश्यामः चेत् समीचीनः विकल्पः भवति एव शिक्षा उद्देश्यानि। एकः पुस्तकरचनाकारः यदा पुस्तकस्य रचनां करोति तस्मिन् समये सः शिक्षण उद्देश्यानि दृष्ट्वा एव सः किं करोति? पुस्तकस्य रचनां करोति एव। अतः समीचीनः विकल्पः भवति शिक्षा उद्देश्यानि इति। परवर्ती प्रश्नं प्रति गच्छामः। उत्तमकक्षा प्रबन्धस्य कृते कस्य ज्ञानम् आवश्यकम् अस्ति? उत्तमकक्षा प्रबन्धन इत्युक्ते एकं सम्यक् रूपेण कक्षा सज्जीकरणार्थं कस्य आवश्यकं भवति? शिक्षा मनोविज्ञानस्य, आधुनिकविज्ञानस्य, तन्त्रज्ञानस्य, कलाज्ञानस्य। कथं नाम समयसारिणी निर्माणं करणीया अस्ति, पुनश्च कथं छात्राणाम् उपवेशनं भवेत्, उपस्थितिः कथं स्वीकरणीया भवेत्, एतत् सर्वकार्यार्थं कस्य आवश्यकता अत्यन्तं महत्त्वपूर्णं भवति? पश्यामः चेत् अत्र समुचितम् उत्तरं भवति एव शिक्षा मनोविज्ञानस्य। उत्तमकक्षा प्रबन्धनार्थं शिक्षा मनोविज्ञानस्य एव ज्ञानं नित्यन्तम् आवश्यकम् अस्ति। यदि शिक्षा मनोविज्ञानं नास्ति, न जानाति चेत् अधिकसमस्या भवति एव। परवर्ती प्रश्नः अस्ति, शिक्षणे छात्राणाम् उत्साहवर्धनाय सहभागितै च किम् अपेक्षितं? दण्डभयं, प्रलोभनं, निन्दनं, पुनर्वलनं।
शिक्षणे छात्राणाम् उत्साहवर्धनार्थं किं करणीयम् अस्माकं पश्यामः चेत् अत्र समीचीन विकल्पः भवति एव पुनर्वलनं सर्वदा छात्राणां कृते किं करणीयं यदापि छात्राः शिक्षणक्षेत्रे छात्राणाम् उत्साहवर्धनं यदि वयं कर्तुम् इच्छामः तेषां कृते दण्डं दद्मः चेत् ते क्षणम् एव तस्य दण्डम् अनुभवन्ति परवर्ति समये ते यथा कथं परिवर्तनं भवन्ति प्रलोभनं दद्मः अच्छा भवान् सम्यक् न पठति अतः एकवारं नाम तेषां कृते किं दातुं शक्नुमः चाकलेह दातुं शक्नुमः किन्तु सर्वदा चाकलेह दातुं समर्थाः वा वयं न निन्दनं कुर्मः भर्त्सनां कुर्मः तेनापि लाभः नास्ति अतः सम्यक् विकल्पत्र किं भवति पुनर्वलनं ते पठितुं न अर्हन्ति ते विषय अवगन्तुं न अर्हन्ति तदर्थं वयं किञ्चित् तेषां कृते विकल्परूपेण प्रयासं कुर्मः किञ्चित् भिन्नरूपेण बोधयामः एव सम्यक् विकल्पः भवति पुनर्वलनम् इति परवर्ति प्रश्नं प्रति गच्छामः पश्यामः परवर्ति प्रश्नः भवति प्राचीनशिक्षायां किं प्रमुखम् आसीत् ब्रह्मचर्यं गुरुभक्ति श्रद्धा उपयुक्त सर्वं पुनश्च एकवारं वदामि ब्रह्मचर्यं गुरुभक्ति श्रद्धा उपयुक्त सर्वं सर्वदा वदामि यदि उपयुक्त सर्वम् इति विकल्पः आगच्छति चेत् सर्वदा सः एव विकल्पः समीचीनं भवति अत्रापि तथैव प्राचीनशिक्षायाः प्रमुखं किम् आसीत् चेत् तत्र सम्यक् किम् आसीत् प्राचीनकाले शिक्षायाः उपयुक्त सर्वं ते ब्रह्मचर्यस्य अपि पालनं कृतवन्तः ते गुरुभक्ति अपि कृतवन्तः ते शिक्षासु श्रद्धामपि दर्शितवन्तः अतः अत्र सम्यक् विकल्पः भवति उपयुक्त सर्वम् इति प्राचीनशिक्षायां किं प्रमुखम् आसीत् उपयुक्त सर्वमेव परवर्ति प्रश्नं प्रति गच्छामः एतेषु एकं मूलभूतं मूल्यं न एतेषु एकं मूलभूतं मूल्यं न भवति सहिष्णुता सत्यं शान्ति एतेषु किं मूलभूतं मूल्यं नास्ति सहिष्णुता सत्यं प्रेम शान्ति पश्यामः चेत् अत्र समीचीनः विकल्पः भवति प्रेम इति छात्राणां सृजनशीलतायाः विकासार्थं किं करणीयं सर्जनशीलता इत्युक्ते छात्राणां लेखनकौशलस्य विकासः पुनश्च ते मनसि यत् चिन्तयन्ति तस्य परिप्रकाशनार्थं वयं किं कर्तुं शक्नुमः छात्राणाम् अवमाननं पुनश्च छात्राणाम् अवलेहनं व्यक्तिशः प्रोत्साहनं छात्रपरीक्षणं छात्राणां सर्जनशीलतायाः विकासार्थं वयं किं कर्तुं शक्नुमः व्यक्तिशः प्रोत्साहनं प्रत्येकं छात्रं वयं किञ्चित् व्यक्तिगतरूपेण बोधयामः एव तं व्यक्तिगतरूपेण किमपि किमपि कर्तुं नाम प्रेरयामः एव तेषां समीपे नाम प्रत्येकस्य छात्रस्य समीपे किमपि कौशलं भवति एव सर्वेषां समीपे किमपि लघु लघु कौशलं भवति एव अतः सर्वदा किं करणीयं व्यक्तिशः प्रोत्साहनं दातव्यम् एव परवर्ति प्रश्नं प्रति गच्छामः शिक्षकस्य कार्यं किम् एकस्य शिक्षकस्य कार्यं किं भवति शिक्षणसामग्रीणां चयनं सङ्घटनं च शैक्षिकनिर्देशनं शैक्षिक उपलब्धेः मूल्याङ्कनम् अथवा उपयुक्तत्रयमपि समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव सर्वदा वदामि यदि त्रयमपि इति विकल्पः आगच्छति चेत् सर्वदा नाम स एव विकल्पः सम्यक् भवति शिक्षकस्य कार्यं किं भवति शिक्षणसामग्रीणां चयनं सङ्घटनं नित्यान्तम् आवश्यकं शैक्षिकनिर्देशनं यत् शिक्षाक्षेत्रे आवश्यकसूचना अस्ति तं पालनं एतदपि सम्यक् अस्ति शैक्षिक उपलब्धेः मूल्याङ्कनम् एतदपि सम्यक् भवति अतः समीचीनं विकल्पम् अत्र पश्यामः चेत् अत्र समीचीनं विकल्पः भवति उपयुक्तत्रयमपि शिक्षकस्य दायित्वम् एतत् सर्वं भवति शिक्षणसामग्रीणां चयनं करोति शैक्षिक निर्देशनाम् अपि पालनं करोति पुनश्च शैक्षिक उपलब्धिनिमित्तमपि मूल्याङ्कनमपि करोति शिक्षा वर्तमानप्रवृत्तिः अस्ति वर्तमानसमये शिक्षा नाम कीदृशी वर्तमानप्रवृत्तिः किम् अस्ति करेण्ट् ट्रेण्ड् किम् अस्ति समाज मनोविज्ञानमुखी सामाजिक मनोविज्ञानमुखी भवति समाज इति अभवत् कलामुखी शास्त्रमुखी विमुखी पश्यामः चेत् अत्र समीचीनः विकल्पः भवति वर्तमानसमये शिक्षायाः वर्तमानसमये किम् आवश्यकमस्ति सामाजिक मनोविज्ञानिकमुखी एव भवति वर्तमानसमये शिक्षा किं करोति वर्तमानसमये सामाजिक मनोविज्ञानिकमुखी एव शिक्षा भवति परवर्ति प्रश्नं प्रति गच्छामः बालके नकारात्मकं चिन्तनं सामान्यतः कस्याम् अवस्थायाम् आगच्छति नकारात्मकचिन्तनं कस्मिन् समये आगच्छति शैशवावस्थायां बाल्यावस्थायां किशोरावस्थायां प्रौढावस्थायां पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव किशोरावस्थायामेव नकारात्मकं चिन्तनमेव बालानाम् आगच्छति परवर्ति प्रश्नं प्रति गच्छामः प्राचीनकाले शैक्षिकसत्रं कदा प्रारभ्यते स्म पूर्वस्मिन् समये शैक्षिकसत्रस्य आरम्भं कदा भवति स्म श्रावणपूर्णिमायां समीचीनं विकल्पं भवति श्रावणपूर्णिमायामेव
पूर्वमेव शैक्षिकसत्रस्य प्रारम्भं भवति स्म। मित्राणि, एते एव केचन अत्यन्त महत्त्वपूर्णप्रश्नाः आसन्। ये प्रश्नाः अपि पूर्वमपि शिक्षाशास्त्री परीक्षासु अपि आसन्। अतः एतेषां विषये तु वयं चर्चितवन्तः। पुनश्च मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्ते।